स्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लव युगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्वलां भगवती वंदे जगन्मातरम् प्राच्या दिशा साधगामी गायत्रेण
छन्दसा अग्निना देवतया अग्नेः श्रीकृष्णा अग्नेः शिरः उपेति दधामि दक्षिणया स्वाहा दिशा दादयामि दैत्यभेन छन्दसा इन्द्रेण देवतया अग्नेः पक्षेण अग्नेः पक्षम् उपेति दधामि प्रतीच्या स्वाहा दिशा साधयामि जागतेन छन्दसा पवित्रा देवतया अग्नेः पुच्छेन अग्नेः पुच्छमुपेति दधामि उदीच्या स्वाहा दिशा साधयामि आनुष्टभेदेत्यानुष्टभेन छन्दसा पवित्रा वरुणाभ्यामिति मित्रा वरुणाभ्यां देवतया अग्नेः पक्षेण अग्नेः पक्षम् वेदि दधामि ऊर्ध्वया त्वा दिशा लालयामि पाङ्क्तेन छन्दसा बृहस्पतिना देवतया अग्नेः पृष्ठेन अग्नेः पृष्ठाम् वेदि दधामि यः वै अपात्मानमित्यप आत्मानो अग्निच्छिनुते अपात्मेत्यप आत्मा अमुष्मिन् लोके भवति यः सात्मानमिति स आत्मानो चिनुते सात् आत्मा अवस्मिन् लोके भवति आत्मेष्टका इत्यात्मानिष्टकाः उपेति दधाति एषः वै अग्नेः आत्मा एव अग्निम् सात्मे दिशा आत्मा अमुष्मिन् लोके भवति यः एव वेदाग्नेः उदधैत्युदाधेयजातेः इषुः युवा नाम तयाः नमः तस्याः जीवन्तः भूयास्माग्नेः दुर्धाकज्ञादियुं जिलामन्यायाते शुभ्रुवा नाम दया नः नदस्याहते नमः दस्याहते वेदि जीवन्तः भूयास्मापञ्चा वै ते अग्नयः यत् हृदयः दधिरित्युदाधि एव नाम प्रथमः रुद्रः द्वितीयः कक्यः तृतीयः जिगुंसिनः चतुर्थः अन्यः पञ्चमः तेभ्यः यत् आहुतेरित्याहुतिः नाजभुजात् अध्वर्यं च यजमानं च प्रेति दहेयो यदयताः आहुतिरित्याहुतिः जुहोति भागधेयेनेति भागा धैर्येनायवायेनान समयति न आद्यो यदि गच्छति जपदः वाक् मे आसन् असोः प्राणैति प्राणः अक्षोः दक्षोः कन्नयोः श्रोत्रं बभुवोः बलं गुरोः वोजः अरिष्टा विश्वानि अङ्गानि तनोः तनुवा सः नमः देहे अस्तु पापांसे अवेदि वै एतस्मादे प्राणादि प्राणाः क्रामन्ति यः अग्ने चन्दन् अधिक्रामदेत्यभिक्रामदे मे आसन्न नः प्राणादि प्राणः इह प्राणादि प्राणान् एव आत्मन् यः रुद्रः अग्नौ यः अभृतपसो यः वोषधीजो यः रुद्रः विश्वा भुवना विवेशेत्याविवेश तस्मै रुद्राय अस्तु आहुविभागा इत्याहुविभागा वै अन्ये रुद्राः अविर्भागा इति हविः भागाः अन्ये रुद्ररुद्रेयमिति सदा रुद्रेयं भूत्वा काव्यदुकां सर्वं एतेन चरमायामित्तकायां नैति दध्याते भागधेयेनेति भागधेयेनायवायेनं शमयति तस्य तु वै सदाग्रेयमिति सदा रुद्रेयमिति आहुः यस्य एतत् अग्नौ क्रियते इति भगवाद्वाः पुरस्तात् पितरात्वायमराजानैति यमाराजानः पितृभिः दक्षिणतः पान्तो आदित्याः त्वा विश्वैः देवैः पश्चात् पान्तो रामः त्वा मारुतः
मरत भेरिति मरुत भे उतो देवाज्येष्ठा प्राप्यादम् अग्ने शरीरस्य
मध्ये अश्वहाुक्तमुच्यमुच्यमानः चुन्न भवतीजमानः अनुपरेति भवति सः अपामिति आद्यस्य ॐ नाजोति एषः वै अग्नेः अन्नमो अवेदे दधाते अस्मात् आहुयः चैव इंद्रजाराज्ञेय कृष्णाय दोलाया राज्ञे गौरा पुरुषराजाकटा क्षिप्रसेनस्य क्षिप्रसेनस्यावर्तिकाज्ञः कुलुङ्गः सिन्धोः कुमारः हिमावत इति हिमावरः अस्ति राजावते प्राजापत्यः ओलालीक्ष्णः सदकंसः धातोः सरस्वति सारिषेदावृषवाकिति पुरुषावाक् सरस्वते सुतावृषवाकिति पुरुषावाक् आरण्यः अजः नकुलः सकाते भौष्णाः वाते क्रौंसः अपान्यते कान्त्रः मकरः कुलीकयः ते अपूप ्याके पैङ्गराजगति पैङ्गराजः भगाय कुशीतकः आदिमादहे वायव्याः दृग्भ्यः अक्रवाकः बलाय अजगरः आपोषजयान्दकः मयिताः मन्यवे अभिदः मन्यवे स्वजयिति राजः कुम्भेन सहिति कुम्भेन सह इति पुष्करा सारः लोहिता हिरि लोहिता अहिते त्वाष्टाः प्रतिश्रुत्काया इति प्रति शुक्रदेवासः पुरुष मृग इति पुरुष मृगः चन्द्रमसे क्रोधा कालका दारुवाघात इति दारु आघातः वनस्पतीनां येनि अह्ने कृष्णः रात्र्यै पिकः शृङ्गारसि निराशीर्षेते अयं मे धातुः कर्कटः सौती बलाका आरिष्यः मयूरः सेनः ते गन्धर्वाणाम् पशूनाम् कपिञ्जलः रुद्राणाम् वित्तिरिः रोहिर कुन्द्रनाथी गौरवतिका ताः अप्सरसाम् अरण्याय समराः विषदः वैश्वदेवगति वैश्वदेवः पित्वः अयङ्कुः कसः ते अनुमत्याः भमासानामित्यभ्रामासाराः मासाम् कश्चनः कलि पुनरो दात्यवः ते श्रीवाञ्जै बृहस्पतये श्रीपुटः सगामि पाङ्गाकसा मां श्रीलवः ते पितॄणां पितॄणां जहगा संवत्सरायेति संवत्सराय लोकाकपोदः उलोकाः ससः ते नैरुता इति नैः नृताः कृतवतुः सावित्रः रौद्रः कृकलाः शमुनिः विप्रकारे स्वरव्याय
हरिणा मारुता ब्रह्मणे सर्गा करक्षो कृष्णा स्वासुरक्षयति जतो अक्षः गर्भवाते ऐषदानामिति दराशानाप्रणये भूङ्क्ष्णा अलजः अन्तरिक्षः मूलः मतुः प्लवहते अवा अदित्ये हरंससा गिरिदि हरंससाति ृदेवर्ण मृग प्रसादगंसः ते ऐन्द्राः अपां मुद्रः अर्यम्ने उपासः शिगुः नकुलः व्याघ्रः ते महेन्द्राजेति महा इन्द्राय आमाया परस्वामेजः कृष्णग्रीमैति कृष्णाग्निमः सारस्वती मेषी बभ्रो सौम्यः पौष्णः श्यामः श्रुतिवृष्ट इति श्रुतिपृष्ठः सारस्वत्यः शिल्पः वैश्वदेव इति वैश्वदेवः ऐन्द्रः अरुणः मारुतः कल्माषः इन्द्राग्नैत्यैरीन्द्र अग्रः चकोहितकिति संहितः रामः सावित्रः वारुणः वेत्वः स्वः गोपला गोमृग इति गोमृगः राजावत्या इति प्राजावत्याः आग्नेयौ कृष्णग्रीवामिति कृष्णग्रीवौ साष्टौ ृष्ठाविति श्रुतिवृष्टौ बारहस्पत्यौ धात्रे पृषोदर इति पुरुषा उदरः सौर्यः बलक्षः पेतिष्ठानये अनेकवदैत्यनेकावतेः लोहितान्द्रिलोहितान्द्रियन्वान् अधोरामावित्यधा रामौ सावित्रौ पौष्णौ रजतनाभिः इति रजतनाभिः वैश्वदेवामिति वैश्वदेवौ प्रसङ्गौतौ वरौ मार्गः कल्माषः आग्नेयः कृष्णः अजः सारस्वती मेषी वारुणः कृष्णः एकशितिपादित्येकाधितिपात् वेत्वाहारण्यवह्नादिति हिरण्यवह्नाः कृतयः पावकाः यासो जातः कश्यपः यासो इन्द्रः अन्ते अवपश्चन्ने जनानां मधोच्छुत इति मधोच्छुता सुचयः याः पावकाः ताः नः आपः सौनाः भवन्तो यदा देवाः दिवि कृण्वन्ति भक्षं याः अन्तरिक्षे बहुधेति बहुधा भवन्ति याः पृथिवीं वयसा उन्नन्ति पुत्राः ताः नः भवन्तो शिवेनाः चक्षुषा शिवयाः सर्वा मेधे सात्वजौ सर्वान् अङ्गेन अप्सुरदः देवः मयि वर्चः बलं वजः नीति दत्तायते अदः सम्रयतीरिति साम्प्रगणेः अहौ अनदता हते तस्मात् चेति नद्यः नाम सातामः नामानि सिन्धवः यत् प्रेषिता इति प्रागिताः वरुणेनाताः शिभम् समवल्कते अवल्कता आत्मोदे इन्द्रः महायतेः तः
तस्मादे आपः अद्वितीयतरा अवगाममित्यवा कापावशन्दवानाः अभिवरदावः इन्द्रावः सतिविदिदसतिविदिवैः तस्मादेवाः नामावः हिताव एकः देवः अभिदे अधिपदेशन्दवानाः भद्राद आपहाग्ने सोमाद्यग्ने सोमो बिभ्रते आपहाय्रसा मधुमृतरंगमाय प्राणेन सह वर्चसा गण्य आते पश्यामि उदा शृणोमि यदि महाघोषः आसा भेजानः अमृतस्यादरि हिरण्यवर्णः अदृपहि मयो भुव इति मयः भुवः तस्मै परमङ्गमावहाय गजायावः जनयथान्तरिक्षे लोकौ अभिदेशयदीयाधराजसो जनेजराजसूयेनाभवन्ति अपहाय अग्नेः भातृयाः यद् अपः अग्नेः उपदधाति उपदधाति भ्रातृया विभोक्त्या भ्रातृया भवति आत्मना अपरेति अस्य भ्रातृयः भवति अमृतं वै आपः अद्भिरेत्यभिः अवतान्तमित्यवतान्तौ अभिदे सिञ्चन्ति नात्यमो यदि रच्छति सर्वौ आयुः यदि यस्यायताः उपधीयन्त इत्युपाधीयन्ते यः ऊचायताः एवं वेदा अन्नौ वै आपः बसवः आपः अन्नौ बसवः अन्नादैत्यन्नादः बसुमानिति बसुमान् भवति यस्य एताः उपधीयन्त इत्युपाधीयन्ते यः ऊचा एताः एवं वेदा द्वादशा भवन्ति द्वादशासाः वत्सरकिति सौ वत्सरः संवत्सरेणेति सौ वत्सरेण एव अस्मै अन्नौ अवेति रुन्धेः पात्राणि भवन्ति पात्रे वै अन्नौ अच्युतेः योनिति सा योनि एव अन्नौ अवेति रुन्धे द्वादशात् पुरुषात् अन्नौ अस्ति अथो इति पात्रान्नच्छिद्यते उपधीयन्त इत्युक्त्वा धीयन्ते यः ऊचः एव वेदाः च कुम्भीः च मिथुनानि भवन्ति मिथुनस्य प्रजाति प्रजयति प्राजया पशुभिरिति पशुभिः मिथुनैः जायते यस्यायताः उपधीयन्ते इत्युपाधीयन्ते याभूतायेनाः एव वेदा शुक्रवै अग्ने सह अध्वर्य
ब्रह्मणा
देवता मे अभीति सिंचति अन्नस्यान्नस्येत्यन्नस्याभीति अन्नस्यान्नस्येत्यन्नस्यावरुध्यावरुध्यैपुरस्तादेवृत्यञ्जनाभीति सिञ्चति पुरस्तादेहि प्रतीचीनम् अन्नम् अद्यते अन्नम् अद्यते येति मुखात् अन्ववस्रावयतीत्यनो अवस्रावयति मुखदा एव अस्मै अन्नाद्यमित्यन्न दधाति अग्नेः त्वा जेनेति साम्राज्येनाभीति सिञ्चामि इति एषा वै अग्नेः सभाधेरायवायनम् अभीति सिञ्चति बृहस्पते साम्राज्येनेति साम्राज्येनाभीति सिञ्चामि इति आह ब्रह्मा वै देवानां ब्रह्मणायवायनम् अभीति सिञ्चति इन्द्रस्य त्वा साम्राज्येनेति साम्राज्येनाभीति सिञ्चामि इति आह इन्द्रियम् एव अस्मिन् मे उपरिष्टात् दधाति एतदे वै राजसो यस्येति राजा सूर्यस्य रूपं यः एवं विद्वान् अग्ने शृणुते उभौ एव लोकौ अभीति जयति याचारा राजसूयेनेति राजा सूयनाय यः च अग्निजितैत्यग्निजितः इन्द्रस्य दुर्वाणस्य दशदेति दशाधा इन्द्रियं वीर्यं परेति अपतत् तत् देवाः सौत्रामन्यासमिति अभरन्ने सूयते वैयः अग्निं चिनुते अग्निं चित्वा सौत्रामन्या यजेत इन्द्रियम् एव वीर्यम् संहृत्येति संहृत्य आत्मन् धत्ते सजोरुजिसाजो अब्धः अयावभिरित्ययावाभिः सजोरुजिसाजोः उषाः अरुणिभिः सजोरुजिसाजो सूर्यः चेतसेना सजोषाभिजिसाजौषौ अश्विनादगं सोभिरितगं सहाभिः रजोरुजिसाजोः अग्निः वै स्वानरायिणाभिः घृतेन स्वाहा संवत्सर इति वत्सरः वै अब्धः मासाः अजावाः उषाः अरुणी सूर्यः चेतसः मे इति अश्विनाः संवत्सर इति संवत्सरः अग्निः वै स्वानरः बसवः इदा बसवः घृतम् संवत्सरमिति संवत्सरं बसवः अनुप्रेति जायन्ते संवत्सरेणेति संवत्सरेण एव अस्मै वसो प्रेति जनयति दर्भस्तम्भ इति दर्भस्तम्भे जुहोति यत् वै अस्याः अमृतं यत् वीर्यं तत् दर्भाः तस्मिन् जुहोति प्रेति एव जायते अन्नादैत्यन्न अधः जक्पति भवति यस्य एवं जक्पति यताः वै देवताः अग्नेः पुरस्ताद्भागा इति पुरस्ताद् भागाः एव प्रीणाति अधो इति चक्षुः एव अग्नेः पुरस्तात् प्रतीति दधाति आनन्दः भवति यः एव वेद आपः वै इदम् अग्रे सलिलम् आसीत् सः प्रजापतिरिति प्रजापतिः पुष्करपर्णक इति पुष्करपर्णे वातः भूतः अलेलायत् सः प्रतिष्ठापति प्रतिष्ठा न अविन्दता सह एतत् अपां कुलायम् अपश्यते तस्मिन् अग्ने अचिनुता तत् इयाम् अभवत् सः लग्नः प्रजा पुरस्तात् उपादधादित्युपादधात् शिरः अभवत् सा प्राची दिगयां दक्षिणतः उपादधादित्युपादधात् सः दक्षिणः पक्षः अभवत् सा दक्षिणादिगया
पश्चाद उपादधादित्युपादधादेवदेवोच्छम् अभवते सा प्रतीचि दिग्यामुत्तरदित्युदुतरतः उपादधादित्युपादधादे सः उत्तर इत्युदुतरः पक्षः अभवते सा उनीचि दिग्याम् उपरिष्टाद उपादधादित्युपादधादे तदे पृष्ठाम् अभवते सा ऊर्ध्वादिके अयम् वै अग्निः पञ्चे पञ्चाष्टकः तस्मादेयते अस्य खनन्ति अभीति इष्टकां गृह्णन्ति अभीति सर्करा सर्वा वै इयं वयोः नक्षेदस्मादेशिमांसे नो न अधीति आसते जायेव विद्वान् अग्नेम् चिनुते प्रदीति एव तिष्ठति अभीति सा जगति आग्नेयः वै ब्राह्मणादस्मादे ब्राह्मणाय सर्वासु दिक्षु अभ्युगम् त्वाम् एव तदे दिशौ अन्विति येति अवाम् वै अग्निः कुलायम् तस्माद् अवः अग्ने हारुकाः त्वाम् एव तदे योनिम् भेदि विशन्ति संवत्सरमिति संवत्सरमुख्यंस्ताद्वितीये संवत्सर इति संवत्सरे आग्नेयम् अष्टाकपालमित्यष्टाकपालम् निर्देववेदे ऐन्द्रं एकादशकपालमित्येकादशकपालं वैश्वदेवमिति वैश्वदेवं द्वादशकपालमिति द्वादशकपालं बारहस्वत्यं सरं वैष्णवं त्रिकपालमिति त्रिकपालं तृतीये संवत्सर इति संवत्सरे अभिजितेत्यभिजिता आयजेत Thank you.
जन्मतः वै ते सहस्रकौ सहस्रमिति सहस्रम् सहस्रम् उपपुत्रान् अविन्दन्ता पृथते प्रतिचेति प्रातया वसुभिरिति ते अगच्छन्तयः एवं विद्वान् एवम् अग्ने भमान कल्याणः పులకలు కప్పుర వసంతాలు గాఢమై
शिनोति आत्मानमिति सा आत्मानम् एव अग्निम् शिनोति सात्पेति सा आत्मा अमुष्मिन् लोके भवति यः एवं वेद शरीरं वै एतत् अग्नेः यदेचित्यः आत्मा वैश्वानरः यदेचिते वैश्वानरं जुहोति शरीरं एव सर्गस्कृत्याभि आरोहति शरीरं वै एतत् यजमानः समिति कुरुते यद् अग्निं चिनुते यदेचिते वैश्वानरं जुहोति शरीरं एव सर्गस्कृत्या आत्मना ज्ञारोहतीत्यभि आरोहति तस्मात् तस्य नावेति जन्ति जीवन् एव देवान् अपीति येति वैश्वानर्यार्चा पुरेषां वेति दधाति वै अग्निः वैश्वानरः तस्य एषा चितिः यत् पुरेषाम् अग्निम् एव वैश्वानरं जुरुते एता वै अग्नेः प्रियातनोः यद् वैश्वानरः प्रियामेव अस्यातनुवा अवेति रुन्धे यो दीक्षामतिरेचयति सप्ताहं रचरन्ति सप्त वैशीर्षण्या प्राणाः प्राणादीक्षा प्राणेरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति असो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि लक्ष्मी प्रचोदयात् स्वाहा ¡Gracias!
चीचू चूचू